हिरण्यवर्णाम् स्वर्णरजतस्रजाम् चन्द्राभिरणैर्लक्ष्मीम् जातवेदो महावः स्वाहा महावः जातवेदो लक्ष्मीमन्वगामिनीम् यशामिरण्यम् विन्देयम् गावस्वम् पुरुषाणः स्वाहा अश्वपूर्वाम् रत्मध्याम् हस्तिनादप्रमोदिनीम् श्रियं देवी मुखवये शिर्मा देवी दुसतां स्वाहां स्वस्तितां हिरण्य प्रकारां मार्जां जगन्तीं तृप्तां सर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामि होपवये श्रियं स्वाहां चन्द्रां प्रभासां यस्यां जगन्तीं श्रियं लोके देवजुष्टामुदाराम् ताम भगवी स्वर्णम अहम प्रपद्ये अलक्ष्मी मे लक्षताम ताम वर्णे स्वाहा आदित्य वर्णे तपसोदि जातो वनस्पति स्तव वृक्षो धरयो तस्य फलानि तपसा गन्तु माया अंतरायश्च माया अलक्ष्मी स्वाहा उपैतु माम देव सखा कीर्तिश्चमणिनाश प्रादुर्भूतो अस्मि राष्ट्रे अस्मि कीर्तिम् वृद्धिम् ददातु मे स्वाहा शुद्धिपासाम् बलाम् ज्येष्ठाम् आलक्ष्मीम् नाश्याम्यहम् अबुद्धिम् असमृद्धिम् च सर्वान्निर्मुज्ये ग्रहा स्वाहा गन्धद्वाराम् दुरादृष्टाम् नित्यपुष्टाम् करिष्यामीम् ईश्वरीम् सर्वभूतानाम् दामि होपवेक्ष्यम् स्वाहा मनसा काम्मा बुद्धिम् वाचः सत्यमतिमयि पशूनाम् रूपमनस्य मयि प्रेषयताम् यतः स्वाहा कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियम् वासे मे कुले मातरम् पद्मालिनीम् स्वाहा नीचदेवी मातरम् श्रियम् वासे मे कुले स्वाहा आग्राम् पुष्करणीम् पुष्टिम् पिङ्गलाम् पद्मालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः स्वाहा आग्राम् यवकर्णीम् यष्टिम् स्वर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः लक्ष्मीमन्वगामिनीम् यशाम् हिरण्यम् प्रभूतम् गावो दाशो अश्वान् विन्देयम् पुरुषाणः स्वाहा यः सुजीव्रतो भूत्वा जुह्या आदाद्यमन्वः सुप्तम् पञ्चदशम् च श्रीकामः सततम् जपे मणिनाश
प्रादुर्भूतो अस्मि राष्ट्रे अस्मि कीर्ति वृद्धिं ददातु मे स्वाहा। शुद्धपिपासां मलां ज्येष्ठां महालक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वाङ्गीर्णं मे ग्रहात् स्वाहा। गन्धद्वारां दुरादृष्टां नित्यपुष्टां करिष्यामीम् ईश्वरीं सर्वभूतानां कामिहोपवेशियम् स्वाहा। मनसः कामाकृतिं वाच सत्यमसिमहि पशूनां रूपमनुष्यं मयि श्रेष्ठतां यशः स्वाहा। कर्तव्येन प्रजाभूता मयि सम्भव कर्तमा श्रियं वासे मे कुले मातरं पद्मालिं स्वाहा। अपश्यन्तु श्रीधानि चिकित्वस्मे निजरे भी मातरम श्रियं वासे मे कुले स्वाहा। आद्रम पुष्करणिं पुष्टिं पिंगलां पद्मालिनी चंद्राम हिरण्यं लक्ष्मीं जात वेदो महावः स्वाहा। आद्रम यकनिं यष्टिं स्वर्णाम हिमालिनीं सूर्याम हिरण्यं लक्ष्मीं जात वेदो महावः स्वाहा। यस्याम् हिरण्यं प्रभुतं गावो दाशो अश्वानिन्द्रियं पुरुषाणां स्वाहा। यः शुचि प्रयतो भूत्वा जुह्या आदाजमन्वहम् सुप्तं पञ्चदशतं च श्रीकामः सततं जपेत् स्वाहा। गावो दाशो अश्वान्
इन्द्रियं पुरुषाणां स्वाहा यः शुचिः प्रयतो भूत्वा जुह्याजमन्वम् सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् स्वाहा।